हिरण्यगर्भाभ्यां नमः वरन्दराभ्यां नमः मातृपितृचरणकमलेभ्यो नमः देवताभ्यो नमः देवताभ्यो नमः ग्रामदेवताभ्यो नमः दानदेवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो वैष्णवेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सर्वेभ्यो सप्तसागरेभ्यो नमः सिद्धिबुद्धिसहिताय गणाधिपतये नमः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यात् सिद्धये जन्मभूमि हनुमन्तं नागेशं धैर्यं ददा लक्ष्मणं वेदतीर्थं च वन्दे हाटकमन्दिरं भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धस्वान्तमीश्वरं वागरधाविव सम्पृक्तौ वागरधा प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वबाधा विनिर्मुक्तो धनधान्यसुधान्वितः मनुष्यो मदप्रसादेन भविष्यति न संशयः हिरण्यगर्भाभ्यां नमः वरन्दराभ्यां नमः मातृपितृचरणकमलेभ्यो नमः देवताभ्यो नमः देवताभ्यो नमः ग्रामदेवताभ्यो नमः दानदेवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो वैष्णवेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सर्वेभ्यो सप्तसागरेभ्यो नमः सिद्धिबुद्धिसहिताय गणाधिपतये नमः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यात् सिद्धये जन्मभूमि हनुमन्तं नागेशं धैर्यं ददा लक्ष्मणं वेदतीर्थं च वन्दे हाटकमन्दिरं भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धस्वान्तमीश्वरं वागरधाविव सम्पृक्तौ वागरधा प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वबाधा विनिर्मुक्तो धनधान्यसुधान्वितः मनुष्यो मदप्रसादेन भविष्यति न संशयः।